पुरुषः सहस्राक्षः सहस्रभात् स भूमिम् विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतम् यच्च भव्यम् पुरामृतत्वस्येषानः यदन्नेनाभिरोहति येतावानस्य महिमा अधोऽध्यायादृश्यपूरुषः पादोऽस्य विश्वाभूतानि त्रिवारस्यामृतम् दिवि त्रिवारोद्भौरैः पुरुषः पादोऽस्येवाभवात् पुनः ततो विष्ठन्यक्रामत् साधनानधरे अभि तस्मात् विराडजायत विराजो अभिपूरुषः स जातो अत्यरिष्टः पश्चाद्भूमिमतो पुरः यत्पुरुषेण अभिषा देवा यज्ञमतन्वत वसन्तो अस्याधीराज्यम् ग्रीष्मयुग्मः शरद्भविः सप्तास्यासन् परिणयः त्रिसप्तसमिधः कृताः देवायज्ञम् तन्वानाः अवर्धम् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन एवायजन्त स्वाध्यार्षयश्चरे तस्माद्यज्ञात् सर्वभूतः सम्भृतम् वृषराज्यम् पशुर्वस्ताश्चक्रे वायव्यान् आन्यान् ग्राम्याश्चरे तस्माद्यज्ञात् सर्वभूतः ऋतः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयारदः कामोह जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषम् व्यधतुः करिधा व्यकल्पयन् मुखम् किमस्य कौ बाहु का भूरूपादा उच्यते ब्राह्मणोऽस्य मुखमासीत्